चतुरङ्गदीपं दर्शयामसे सदाक्षराय विद्महे शक्तिगस्ताय धीमहि तन्नो षण्मुखः प्रचोदयात्। घोरेभ्यो घोरेभ्यो घोरघोरद्रीभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। षण्मुखाय नमः। द्वितीयदीपं दर्शयामसे तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात्। द्वितीयभूतो वै रमेशः। ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो। कार्तिकेयाय विद्महे शक्तिगस्ताय धीमहि तन्नो स्कन्दः प्रचोदयात्। सुब्रह्मण्य स्वामिने नमः। एकदीपं दर्शयामसे। मानो महान्त